श्रीगणेशाय नमः। अथ श्री हनुमत्स्तोत्रम्। नमो हनुमते तुभ्यं नमो मारुतसूनवे। नमः श्रीरामभक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेदकारिणे ते नमो नमः। मेघनादमखध्वंसकारिणे ते नमो नमः। अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः। अक्षस्यवधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋक्षवानरवीरौघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयःपाषाणतरणकारणाय नमो नमः। बालार्कमण्डलग्रासकारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमायाविनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः। कौपीनवाससे तुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भकारिणे वनचारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठाद्भयं नहि। दिव्ये भूतभये व्याधौ विषेस्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः। तस्य क्वापि भयं नास्ति हनुमत्स्तव पाठतः सर्वदा वै त्रिकालं च
पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्ष्येण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः। अथ श्रीमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखाः प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चात् वामपादेन संस्पृशन् एवं कृत्वा न सन्देहः ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम। श्रीहनुमत् मङ्गलदेवार्पणमस्तु। नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेदकारिणे ते नमो नमः। मेघनादमखध्वंसकारिणे ते नमो नमः। अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः। अक्षस्यवधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋक्षवानरवीरौघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः। बालार्कमण्डलग्रास
कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससे तुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भ कारिणे वनचारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठाद्भयं नहि दिव्ये भूतभये व्याधौ विषेस्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तव पाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्ष्येण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः अथ श्रीमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखाः प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चात् वामपादेन संस्पृशन् एवं कृत्वा न सन्देहः ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना
सप्रीयतां तु भौमोद्य तुष्टो भूयात् सदा मम। श्रीहनुमत् मङ्गलदेवार्पणमस्तु। नमो हनुमते तुभ्यं नमो मारुतसूनवे। नमः श्रीरामभक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेदकारिणे ते नमो नमः। मेघनादमखध्वंसकारिणे ते नमो नमः। अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः। अक्षस्य वधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋक्षवानरवीरौघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयःपाषाणतरणकारणाय नमो नमः। बालार्कमण्डलग्रासकारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमायाविनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः। कौपीनवाससे तुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सङ्ख्ये सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भकारिणे वनचारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठाद्भयं नहि। दिव्ये भूतभये व्याधौ विषेस्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः। तस्य क्वापि भयं नास्ति हनुमत्स्तव पाठतः
सर्वदा वै त्रिकालं च पठनीयमिदं स्तवम् सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्ष्येण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः। अथ श्रीमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखाः प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चात् वामपादेन संस्पृशन् एवं कृत्वा न सन्देहः ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम। श्रीहनुमत् मङ्गलदेवार्पणमस्तु। नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेदकारिणे ते नमो नमः। मेघनादमखध्वंसकारिणे ते नमो नमः। अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः। अक्षस्यवधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋक्षवानरवीरौघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः।
बालार्कमण्डलग्रासकारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमायाविनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससे तुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भ कारिणे वनचारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठाद्भयं नहि दिव्ये भूतभये व्याधौ विषेस्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तव पाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्ष्येण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः अथ श्रीमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखाः प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चात् वामपादेन संस्पृशन् एवं कृत्वा न सन्देहः ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन
भौमेन महितात्मना सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम। श्रीहनुमत् मङ्गलदेवार्पणमस्तु। नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेदकारिणे ते नमो नमः। मेघनादमखध्वंसकारिणे ते नमो नमः। अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः। अक्षस्यवधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋक्षवानरवीरौघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयःपाषाणतरणकारणाय नमो नमः। बालार्कमण्डलग्रासकारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमायाविनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः। कौपीनवाससे तुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भकारिणे वनचारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठाद्भयं नहि दिव्ये भूतभये व्याधौ विषेस्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति
हनुमत्स्तव पाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्ष्येण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः। अथ श्रीमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखाः प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चात् वामपादेन संस्पृशन् एवं कृत्वा न सन्देहः ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम। श्रीहनुमत् मङ्गलदेवार्पणमस्तु। नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेदकारिणे ते नमो नमः। मेघनादमखध्वंसकारिणे ते नमो नमः। अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः। अक्षस्यवधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋक्षवानरवीरौघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरण
कारणाय नमो नमः। बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः। कौपीनवाससे तुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भ कारिणे वनचारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठाद्भयं नहि दिव्ये भूतभये व्याधौ विषेस्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तव पाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्ष्येण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः। अथ श्रीमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखाः प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चात् वामपादेन संस्पृशन् एवं कृत्वा न सन्देहः ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती
शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम। श्रीहनुमत् मङ्गलदेवार्पणमस्तु। नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेदकारिणे ते नमो नमः। मेघनादमखध्वंसकारिणे ते नमो नमः। अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः। अक्षस्य वधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋक्षवानरवीरौघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयःपाषाणतरणकारणाय नमो नमः। बालार्कमण्डलग्रासकारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमायाविनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः। कौपीनवाससे तुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सङ्ख्ये सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भकारिणे वनचारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठाद्भयं नहि दिव्ये भूतभये व्याधौ विषेस्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः
तस्य क्वापि भयं नास्ति हनुमत्स्तव पाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्षेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः। अथ श्रीमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखाः प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चात् वामपादेन संस्पृशन् एवं कृत्वा न सन्देहः ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम। श्रीहनुमत् मङ्गलदेवार्पणमस्तु। नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेदकारिणे ते नमो नमः। मेघनादमखध्वंसकारिणे ते नमो नमः। अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः। अक्षस्यवधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋक्षवानरवीरौघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे
पयः पाषाणतरण कारणाय नमो नमः। बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः। कौपीनवाससे तुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भ कारिणे वनचारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठाद्भयं नहि दिव्ये भूतभये व्याधौ विषेस्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तव पाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्षेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः। अथ श्रीमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखाः प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चात् वामपादेन संस्पृशन् एवं कृत्वा न सन्देहः ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्
भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम। श्री हनुमत् मंगलदेवार्पणमस्तु। नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेदकारिणे ते नमो नमः। मेघनादमखध्वंसकारिणे ते नमो नमः। अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः। अक्षस्यवधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋक्षवानरवीरौघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयःपाषाणतरणकारणाय नमो नमः। बालार्कमण्डलग्रासकारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमायाविनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः। कौपीनवाससे तुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भकारिणे वनचारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठाद्भयं नहि दिव्ये भूतभये व्याधौ विषेस्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत् स्तोत्रं प्रमुच्येत
भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तव पाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्षेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः। अथ श्रीमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखाः प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चात् वामपादेन संस्पृशन् एवं कृत्वा न सन्देहः ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम। श्रीहनुमत् मङ्गलदेवार्पणमस्तु। नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेदकारिणे ते नमो नमः। मेघनादमखध्वंसकारिणे ते नमो नमः। अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः। अक्षस्यवधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋक्षवानरवीरौघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां
यन्त्राणां स्तम्भकारिणे पयः पाषाणतरण कारणाय नमो नमः बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससे तुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भ कारिणे वनचारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठाद्भयं नहि दिव्ये भूतभये व्याधौ विषेस्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तव पाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्ष्येण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः अथ श्रीमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखाः प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चात् वामपादेन संस्पृशन् एवं कृत्वा न सन्देहः ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति
येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम। श्री हनुमत् मंगलदेवार्पणमस्तु। नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेदकारिणे ते नमो नमः। मेघनादमखध्वंसकारिणे ते नमो नमः। अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः। अक्षस्य वधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋक्षवानरवीरौघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयःपाषाणतरणकारणाय नमो नमः। बालार्कमण्डलग्रासकारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमायाविनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः। कौपीनवाससे तुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भकारिणे वनचारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठाद्भयं नहि दिव्ये भूतभये व्याधौ विषेस्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे
पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तव पाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवम् सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्षेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः अथ श्रीमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखाः प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चात् वामपादेन संस्पृशन् एवं कृत्वा न सन्देहः ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम श्रीहनुमत् मङ्गलदेवार्पणमस्तु।